संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः गुरुप्रजाभ्यो भजन्नः पशुभ्यः तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्याम् उत्तरायणे ग्रीष्मऋतौ महामाङ्गल्यप्रथमासोत्तमे पुण्यपवित्रे शुभे विघ्नता परिसमाप्त्यर्थं महागणपति नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः गुरुप्रजाभ्यो भजन्नः पशुभ्यः तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्याम् उत्तरायणे ग्रीष्मऋतौ महामाङ्गल्यप्रथमासोत्तमे पुण्यपवित्रे शुभे विघ्नता परिसमाप्त्यर्थं महागणपतिस्मरणं च करिष्मुतते नमः जाते रुद्रशिवातनूरघोरा पापकासिनी सन्तमया गिरिसन्ता विजागती जामि पुंगिरिसन्तास्ते विभर्गतवे शिवाङ्गिरित्रताङ्कुरुमाहित्वा तमम्बा विधियन्धनुः कपर्दिनो विशल्यो बाणवान्नुदाहार्याः सादृष्टो मृडत्वां गन्धर्वा आकनस्त्वामिन्द्रत्वां बृहस्पति जद्देवे पुत्र्यायुगन्तन्नो अत्पुत्र्यात् नमो बिल्बिने च कवचिने च नमो बर्मिणे च परूथिने च नमः धृताय च धृतसेनाय देवता वरुणो दे कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि धीरस्तु उत्तरोत्तरवृद्धिरस्तु श्रीविश्वेश्वरः प्रसन्नोऽस्तु सत्या सन्तु यजमानस्य कामाः नमः पार्वतीपतये हर हर महादेव नमः शम्भवे शम्भवे नमो नमः शम्भवे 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 तमयो भवे मयो भवे च शम्भवे चमयो भवे शम्भवैति शम्भवे तमयो भवे मयो भवे तमयो भवे तमयो भवे आय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः गुरुप्रजाभ्यो भजन्नः पशुभ्यः तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्याम् उत्तरायणे ग्रीष्मऋतौ महामाङ्गल्यप्रथमासोत्तमे पुण्यपवित्रे शुभे विघ्नता परिसमाप्त्यर्थं महागणपतिस्मरणं च करिष्मुतते नमः जाते रुद्रशिवातनूरघोरा पापकासिनी सन्तमया गिरिसन्ता विजागती जामि पुंगिरिसन्तास्ते विभर्गतवे शिवाङ्गिरित्रताङ्कुरुमाहित्वा तमम्बा विधियन्धनुः कपर्दिनो विशल्यो बाणवान्नुदाहार्याः सादृष्टो मृडत्वां गन्धर्वा आकनस्त्वामिन्द्रत्वां बृहस्पति जद्देवे पुत्र्यायुगन्तन्नो अत्पुत्र्यात् नमो बिल्मिने च कवचिने च नमो बर्मिणे च परूथिने च नमः धृताय च धृतसेनाय देवता वरुणो दे कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि धीरस्तु उत्तरोत्तरवृद्धिरस्तु श्रीविश्वेश्वरः प्रसन्नोऽस्तु सत्या सन्तु यजमानस्य कामाः नमः पार्वतीपतये हर हर महादेव नमः शम्भवे शम्भवे नमो नमः शम्भवे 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 तमयो भवे
नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः गुरुप्रजाभ्यो भजन्नः पशुभ्यः तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां उत्तरायणे ग्रीष्मऋतौ महामाङ्गल्यप्रथमासोत्तमे पुण्यपवित्रे शुभे विघ्नता परिसमाप्त्यर्थं महागणपतिस्मरणं च करिष्मुतते नमः जाते रुद्रशिवातनूरघोरा पापकासिनी सन्तमया गिरिसन्ता विजागती जामि पुङ्गिरिसन्तहते विभर्गतवे शिवाङ्गिरित्रताङ्कुरुमायित्वा तमम्बा विजयन्धनुः कपर्दिनो विशल्यो बाणवान्नुदार्याः तादृष्टो मृडत्वाङ्गन्धर्वा आखनत्वामिन्द्रस्त्वां बृहत्पद्मा जद्देवे पुत्र्यायुगन्तन्नो अस्तुत्र्याय नमो बिल्मिने च कवचिने च नमो बर्मिणे च परूपिणे च नमः श्रुताय च श्रुतसेनाय देवता वरुणो दे कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि धीरस्तु उत्तरोत्तरवृद्धिरस्तु श्रीविश्वेश्वरः प्रसन्नोऽस्तु सत्या सन्तु यजमानस्य कामाः नमः पार्वतीपतये हर हर